गोपालविंशतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे बृन्दावनचरम् वल्लभीजनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वन्दे बृन्दावनचरम् वल्लभीजनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वाचं निजाङ्करसिकां प्रसमीक्षमाणो वक्त्रारविन्दविनिवेशितपाञ्चजन्यः वर्णत्रिकोणरुचिरेवरपुण्डरीके बद्धासनो जयति वल्लभचक्रवर्ती। आम्नाय गन्धिरुदितस्फुरिताधरोष्ठम् आस्राविलेक्षणमनुक्षणमन्दहासम् गोपालडिम्बवपुषं कुहनाजनन्याः प्राणस्थनन्दयमवैमि परं पुमांसम्। आविर्भवत्वनिभृताभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् दध्नानि मन्थमुखरेण निबद्धताळम् नाथस्य नन्दभवने नवनीतनाट्यम्। हर्तुं कुम्भे विनिहितकरः स्वादुहय्यङ्गवीनम् दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषाम्। पायादीशत्प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्यागोपः सपति नयने मीलयन् विश्वगोप्ता। व्रजयोषितपाङ्गवेधनीयम् मधुराभाग्यमनन्यभोग्यमीडे वसुदेववधूस्तनन्धयं तत् किमपि ब्रह्मकिशोरभावदृश्यम्। परिवर्तितकन्धरं भयेन स्मितफुल्लाधरपल्लवं स्मरामि विटपित्वनिरासकं कयोश्चित् विपुलोलूखलकर्षकं कुमारम्। निकटेषु निशामयामि नित्यम् निगमान्तैरधुनापि मृग्यमाणम् यमलार्जुनदृष्टबालकेलिम् यमुना साक्षिकयौवनं युवानम्। पदवीमदवीयसीं विमुक्तेः अटवीसम्पदमम्बुवाहयन्तीम् अरुणाधरसाभिलाषवंशाम् करुणां कारणमानुषीं भजामि। अनिमेषनिषेवणीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते कलहायितकुन्तलं कलापैः करुणोन्मादकबिभ्रमं महो मे। अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः अनघस्मितशीतलैरसो माम् अनुकम्पासरिदम्बुजैरपाङ्गैः। अधराहितचारुवंशनाळाः
मकुटालम्बिमयूरपिञ्छमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभास्सन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् हृदि मुग्धशिखण्डमण्डनो लिखितकेन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्भोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनाम् शिथिलवलयशिञ्जाशीतलैर्हस्ततालैः अखिलभुवनरक्षा गोपवेशस्य विष्णोः अधरमणिसुधायां वंशवान् वंशनाळः चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तंसस्फुरितचिक्रो बन्धुजीवं दधानः गुञ्जाबद्धां मुरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी लीलायष्टिं करकिसलये दक्षिणे नस्य धन्याम् अंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिक्रो गोपकन्या भुजङ्गः प्रत्यालीढस्थितिमधिगतां प्राप्तगाढाङ्कपालिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारिक्रीडा निबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम् सव्रीडाभिस्तदनुवसने ताभिरभ्यर्च्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम् सव्रीडाभिस्तदनुवसने ताभिरभ्यर्च्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।